शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहर विरिञ्चाधिपिरपि प्रणन्तं स्तोतं वा कथमकृतपुण्यः प्रभवति तनीयांसं पांसं तव चरण पङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलो वहत्येनं सौरिः कथमपि सहस्रेण शिरसाम् अरह संशुद्ध्यैनं भजति भसितो धूलन विधिम् अविद्यानाम् अन्तस्तिमिरमिहिर द्वीपनगरी जडानां चैतन्यस्तभकमकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिक जन्मजलधौ निमग्नानां दंष्ट्र मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवरभीत्याभिनय भयत्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणा एव निपुणौ हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननी पुरनारी भूत्वा पुररिपुमपि क्षोभमानयत् स्मरोऽपि त्वां नत्वा रतिनयन लेहेन वपुषा मुनीनाम् अप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पौ मोर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गते लब्ध्वा जगदिदम् अनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभ कुम्भस्तननत परीक्षिणा मध्ये परिणत शरच्चन्द्र वदना धनुर्बाणान् पासं शृणिमपि ददाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्क निलयां भजन्ति त्वां धन्याः कतिचन चिदानन्द लहरी महीमूलाधारे
कमपि मणिपुरे हुतवहं स्थितं स्वादिष्टाने हृदि मरुतम् आकाशम् उपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सह रहसि पत्य विहरसे सुधाधारासारैः चरणयुगल अन्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वामोम्यं भुजगनिभम् अद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलास्रत्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्यात् अमरललनायान्ति मनसा तपोभिः दुष्प्राप अपि गिरीश सायुज्य पदवीम् नरं वर्षीयासं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात्रुच्चत्काञ्चः विगलितदुकूल युवतयः शितौ षट्पञ्चाशत्तिसमधिकपञ्चाशदुदके हुतासे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति मयूखास्तेषाम् अप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां परत्रासत्राणां स्फटिकघुटिकां पुस्तककरां सकृन्नत्वां नत्वां कथमिव सतां सन्निदधते मधुक्षीर द्राक्ष मधुरि मधुरिणाः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिः वाग्भिः विदधति सतां रञ्जनमामि सवित्रीभिर्वाचां शशिमणिशिलाभङ्ग रुचिभिः
वसिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरचिभिः वचोभिर्वाग्देवी वदन कमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वा ऊर्वीम् अरुणिमनिमग्नां स्मरति यः भवन्तस्य तस्य ध्वनहरिण सालीननयनाः सहोर्वस्य वस्याः कदि कतिन गीर्वाण गणिकः मुखं बिन्दुं कृत्वा कुचयुगम् अधस्तस्य ददतो हरार्थं जायेभ्यो हरमहिषिते मन्मदकलां स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीम् अप्यासो भ्रमयति रवीन्दु स्तनयुगाम् हिरन्तीम् अङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वाम् आदत्ते हिमकर शिलामोतिनिवयः ससर्पाणां दर्पं समयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधार शिरया तटिल्लेखा तन्वीं तपनसि वैश्वानरमयीं निषण्णां षण्णाम् अपि उपरि कमलानां तव कलां महापद्माटव्यां मुदितमलमायेन मनसा महान्तः पसन्तः ददति परमानन्द लहरी भवानी त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पादवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीरजित पदा त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलम् अरुणाभं त्रिनयनं कुचाभ्याम् आलम्ब्रं कुटिलसि चूडाल मकुटम् जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेत समपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदितमनुगृह्णाति च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोः भ्रूलतिकयोः त्रयाणां देवानां
त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयो या विरचिता तदा हि त्वत्पादो द्वहन मणिपीठस्य निकटे स्थिता हेते सस्वन् मुकुलित करोत्तं स मकुटः विरिञ्चिः पञ्चत्वं व्रजति हरिः आप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनं वितन्त्री माहेन्द्री विततिरपि सम्मीलितदृश महासंहारेऽस्मिन् विहरति सती त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्या क्रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलम् आत्मार्पणदृश पर्याय तव भवतु यन्मे विलसितुम् सुधामपि आस्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतम् अखाद्य दिविशदः कराळं यक्ष्वेणं कबलितवतः कालकलना न सम्भोः तन्मूलं तव जननी ताटङ्क महिमा किरीटं वैरिञ्चं परिहरपुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटं प्रणम्रे स्वेतेषु प्रसवोपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोति विजयते स्वदेहोद्भूताभिः गृणिभिः अणिमाद्याभिः अभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम् ऋतुषष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थिततत्तसिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वनिर्बन्धात् अखिलपुरुषार्थैक घटना स्वतन्त्रं ते तन्त्रं क्षितितलम् अवातीतरम् इदम् शिवशक्तिः कामः क्षितिरधरविसीत किरणः स्मरोऽहं सह शक्र तदनु च परामार हारयः हमिहृल्लेख्याभिः तिसृभिः अवसानेषु घटितः भजन्ते वर्णास्ते तव जननि नाम वयवता स्मरं योनिं लक्ष्मीं
त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुण निबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधारा पुतिसतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानम् अनघम् अतः शेषशेषी त्वयम् उभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्द परयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारदिरसि त्वमापः त्वं भूमिः त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्त्वं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपास्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम् अविषये निरालोके लोके निवसति भालोक भुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसिता ययोः कान्त्या यान्त्याः शशिकिरणसारूप्य सरणेः विधुत्तान्त द्वान्त विलसति चकोरीव जगति समुन्मीलसंवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महता मानसचरं यदालापादष्टा दशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणम् अखिलम् अद्वयः पय इव तव स्वादिष्टाने हुतवहम् अधिष्ठाय निरतं तमीडे संवत्तं जननि महति ताञ्च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरम् उपचारं रचयति तटित्वं त्वं शक्त्या तिमिरपरिपन्थी स्फुरणया स्फुरन्नानारत्नाभरण परिणदेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सह समययालास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यां एताभ्याम् उदयविधिम् उद्दिश्य दयया सनादाभ्यां जज्ञे
जनकजननीम् अजगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडेयच्छाय चूर्णसबलं चन्द्रसकलं धनुः सौनासीरं किमिति न निबध्नाति दिशणाम् धुनोतु ध्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजम् उपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलामधनवाटी विटपिना तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहः स्रोतः सरणिरिव सीमन्त सरणिः वहन्ति सिन्धूरं प्रबलकबरी भारतिमिर द्विषामृन्दैः बन्दीकृतम् इव नवीनाककिरणम् अराळैः स्वाभाव्यात् अलिकलभसश्रीभिः अलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरेयस्मिन् दशनरुचिकं जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षु मधुलिहः ललाटं लावण्या ज्योतिविमलम् आभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्न्यासात् उभयमपि सम्भूय च मिधः सुधालेपस्योतिः परिणमतिराक हिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकर रुचिभ्यां द्रुतगुणं धनुर्मन्ये सव्ये तरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनम् अर्कात्मकतया त्रियामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोः अन्तरचरी विशालकल्याणी स्फुटरुचिर अयोध्या कुवलयैः कृपाधारा किमपि मधुरा आभोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवं तत्नामा व्यवहरण योग्या विजयते
कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षं व्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गाद् अळिकनयनं किञ्चित् अरुणम् शिवे शृङ्गारात्र तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिसनयने विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्य जननी सखीषु स्मेराते मयि जननी दृष्टिः सकरुणा गते कर्णाभ्यनं गरुत इव पक्ष्माणि दधति पुराम्भेतु चित्त रसमरसविद्रावणफले इमे नेत्रे गोत्रा धरपतिकुलोत्तं सकलिके तव कर्ण कृष्ण स्मरसरविलासं कलयतः विभक्तत्रैवन्यं व्यतिकरितलीलां जनतया विभाति त्वन्नेत्र त्रिदयमिदं ईशानदयिते पुनः स्रष्टं देवान् द्रुहिण हरिरुद्रान् उपरतान् रजः सत्वं बिप्रतमा इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपरादीन हृदये दयामित्रैर्नेत्रैः अरुणधवला श्यामरुचिभिः नदः सोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदम् अनघम् निमेषोन्मेषाभ्यां प्रलयम् उदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्या तनये त्वदन्मेषा ज्ञातं जगदिदम् अशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे गर्णे जपनयनपै शून्यचकिताः निलीयन्ते तोये नियतमनिमेषाः शपरिकाः इया च श्रीबद्धा चदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशिजविघटय्य प्रविशति दृशद्राघीयस्य दरदलितनीलोत्पलरुच दवीयां संतीनं स्नपय कृपया माम् अपि शिवे अनेनायं धन्योः भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अराळन्ते पाळियुगळम्
अगराजन्या तनये न केषाम् आधत्ते कुसुमसरकोदण्ड कुतुकं तिरस्सिनो यत्र श्रवणपदम् उल्लङ्घ्य विलसन् अपाङ्गो व्यासङ्गो दिशति सरसन्धान दिशणाम् स्फुरद्गण्डमोद प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखम् इदं मन्मथरथं यमारुह्य द्रुह्यति अवनिरतमक्केन्दुचरणं महावीरो मारः प्रमदपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौसलहरिः पिबन्त्याः सर्वाणि श्रवणचुलुका आभ्यामविरलं चमत्कारश्लाघ चलितशिरसः कुण्डलगणो जनत्कारैतारैः प्रतिवचनम् आचष्ट इव ते असौ नासावंसः तुहिनगिरिवंश ध्वजपट्टी त्वदीयो नेदीयः फलतु फलम् अस्माकम् उचितं वहन्त्यन्तर्मुक्तः शिशिरकरनिःश्वासगलितं समृद्ध्य यत्तासां बहिरपि च मुक्त मणिधरः प्रकृत्या रक्तायस्तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागात् अरुणिमं तुलामध्या रोढुं कथमिव विलज्जेत कलया तुलामध्या रोढुं कथमिव विलज्जेत कलया मितज्योत्स्ना जालं तव वदनचन्द्रस्य पिबतां चकोरानाम् आसीद् अतिरसतया चञ्चुजडिमा अतस्ते सीतांसो अमृतलहरी आम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकधिया अविश्रान्तं पच्यु गुणगणकधाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्च विमयी सरस्वत्या मोतिः परिणमति माणिक्यवपुषा रणे जित्वा नैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डांस त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्र उपेन्द्रैः शशिविशद कर्पूर सकलाः विलीयन्ते माता तव वदनताम्बूल कवलाः विपञ्च गायन्ति विविधम् अपदानं
पशुपते त्वयारब्धे वक्तुं चलिता शिरसा साधुवचने तदीयै माधुर्यैः अपलपिततन्त्री कलरवां निजां वीणावाणी निचुलयति चोळेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेन उदस्तं मुहादरपानाकुलतया करग्राह्यं शम्भोः मुखमुखरवृन्तं गिरिसुते कथं कारं ब्रूमः तव चुबुकम् औपम्यरहितम् भुजाश्लेषा नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनाळ श्रियमियं स्वतः श्वेताकाल गुरुबहुलजम्बाल मलिना मृणालीलालित्यं वहति यदधो हारलतिका मृणालीलालित्यं वहति यदधो हारलतिका गले रेखातिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्दा प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविध मधुरराग करभुवां विराजन्ते नानाविध मधुरराग करभुवां त्रयाणां ग्रामाणां स्थितिनियम सीमानैवते मृणाली मृद्वीनां तव भुजलतानां चतस्रुणां चतुर्भिः सौन्दर्यं सरसिजभवः स्तौति वदनैः नखेभ्यः सन्त्रस्य प्रथममदनादन्धकरिपोः चतुर्णां शेषाणां समम् अभय अस्तार्पणधिया नखानां उद्योतैः नवनलिनरागं विहसतां कराणान्ते कान्तिं कथय कथयामः कदमुमे कयाचित्वा साम्यं भजतु कलया हस्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाचारसचनं समं देवी स्कन्दा दीपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्क कुलितहृदयो हासजनकः सकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पर्धौ नगपतिपताके मनसि नः पिबतौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदना क्रौञ्चदलनौ वहत्यम्बास्तम्भे रम धनुजकुम्भा प्रकृतिभिः समारब्धां मुक्तां अणिभिः अमलम् आरलतिकां कुचाभोगो बिम्बाधरा रुचिभिः अन्तः सबलितां प्रतापव्यामिश्रां
पुरदमयितुः कीर्तिमिव ते तव स्तन्यो मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुः आस्वादतमयत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिः आवलिढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः समुत्तस्तौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावळि रीति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृसे मध्ये किञ्चित् तव जननि यद्भाति सुधिया विमर्दादन्योन्यं कुचकलशयोः अन्तर्गतं तनुभूतं व्योमा प्रविशदिव नाभिं कुहरिणी स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमसरतेजोहुतभुजः रते लीलागारं किमपि तव नाभिगिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते नारीतिलक सनकैः तृच्यतैव चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्था स्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्य सिद्य तटघटितकूर्पासबिधुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिदानदं देवी त्रिवलिलवलिवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजा नितम्बादाचिद्य त्वयि हरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बा प्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां सुण्डान् कनककदली काण्डपटली उभाभ्याम् ऊरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानोभ्यां विबुधकरिकुम्भ द्वयमसि पराजेतुं रुद्रं द्विगुणसरगर्भौ गिरिसुते निषङ्गौ झङ्गेते विषमविशिखो बाडमकृत यदग्रे दृश्यते दशसरफलाः पादयुगली नखाग्राचद्मानः सुरमकुटसाणैक
निशिताः स्तुतीनां मुद्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पादः पशुपतिजटाजूटतटिनी ययोः लाक्षालक्ष्मीः अरुणहरि चूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयति अत्यन्तं यदभिहननाय स्पृहयते पशूनां ईशानः प्रमदवनकङ्केळि तरवे वृषा कृत्वा गोत्रस्खलनम् अधवैलक्षणमितं ललाटे भत्तारं चरणकमले ताडयति ते चिरादन्तः सव्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितं ईशान विपुनः हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपादं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयत चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवी विपदा कथं नीतं सद्भिः कठिना कमठी कत्परतुला कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायान्यस्तं दृशति दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशिशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वः स्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमणिसमह्नाय ददतौ ददाने दीनेभ्यः श्रियमणिसमासानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तबकसुभके यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयं निवारब्धु मनसः स्थलन्तस्ते खेलं भवनकलहंसन जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्छलाद् आचक्षाणां चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरि रुद्रेश्वरभृतः शिवः स्वच्छच्छाया घटितकपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो
रस इव दृशां दोग्धिकुतुकम् अरळकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुफलशोभा कुचतटे प्रसन्तन्वी मध्ये मृदुरसिजारोहविषये जगत्रातुं शम्भो जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरा विधि भूयो मोयो निबिडयति नूनं तव कृते पुराराते अन्तः पुरमसि ततस्त्वचरणयोः सपर्या मर्यादा तरलकरणानाम् असुलभा तथा हेते नीताः शतमखमुखा सिद्धिमतुलां तव द्वारोपान्त स्थितिभिः अणिमार्जाभिः अमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्याम् आसङ्गः कुरवकतरोरपि असुलभः गिरामहो देवीं द्रुहिण गृहिणी आगमविदो हरेः पत्नी पद्मां सहचरीम् अद्रितनयां तुरीया कापि त्वं दुरधिगमनिसीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कदय कलितालक्तकरसं पिबेयं विद्यादि तव चरणनिन्ने जनजलम् प्रकृत्या मूकानाम् अपि च कविताकारणतया कदा दत्ते वाणी मुखकमलताम्बूल रसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव क्षपितपशुपासा व्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रतीपज्वालाभिः दिवसकरनीराजन विधिः सुधासूते चन्द्रो फलजललवैरग्यरचना स्वकीयम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिः वाग्भिः तव जननिवाचां स्तुतिरियम् ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.